श्रुते विशीर्य शल्यानामुका शिवो नः सुमना भव विजन्तनर्कपर्दिनो विशल्यो बाणवागुमुत अनेकन्नस्येशवावुरश्च निशङ्करिः याते हेतिर्मेडुष्टमहस्ते बभूव देदनुः विश्वतस्त्वमयक्ष्मया परिद्भुजा नमस्ते अस्त्वायुधाय नातदाय धृष्णवे उभाभ्यामुददे नमो बाहुभ्याम् नवदन्मने परिचेदन्मनो हेतिरस्मान् वृणत्व विश्वतः अतो ययितिस्तवारे अस्मिन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्री महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशा पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय द्विषीमते मदीना पदये नमो नमो बभ्लुषाय विव्याधिनेन्नाना पदये नमो नमो हरिकेशायोपवीतिने पुष्टाना पदये नमो नमो भवस्य हेत्यै जगता पदये नमो नमो रुद्राय तथा क्षेत्राणां पदये नमो नमः सूताय हन्त्याय वनानां पदये नमो नमो रोहिताय पदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवर्षिता औषधीनां पदये नमो नमः उच्चैर्घोषाय ग्रन्थयते वद्यीनां पदये नमो नमः कृत्सवीदाय धावते सत्त्वनां पदये नमः नमः सहमानाय निव्याधिना व्याधिनीनां पदये नमो नमः क्रतुवाय निषङ्गिने सेनानां पदये नमो नमो निषङ्गिन इषुतिमदे तस्करा पदये नमो नमो वञ्चते परिवञ्चते सायूनां पदये नमो नमो निषेरवे परिचरायारण्यानां पदये नमो नमः श्रीकाविद्योजिगानं सत्योमुष्णदां पदये नमो नमो कञ्चरप्रग्रन्थानां पदये नमो नमः श्रीगिरे गिरिचराय लुच्चानां पतये नमो नमः शिशुमध्योदन्तादिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिचरानेभ्यश्च वो नमो नमः आयुच्छद्यो विसृगत्यश्च वो नमो नमः सद्यो विद्युत्यश्च वो नमो नमः आहीनेभ्यः शयानेभ्यश्च वो नमो नमः सपद्यो जागृतभ्यश्च वो नमो नमः तिष्ठद्यो तावभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः श्रेभ्योश्वरवनिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगनाभ्यस्रगमनेभ्यश्च वो नमो नमः कृत्सेभ्यो कृत्सवदिभ्यश्च वो नमो नमः प्रातेभ्यो प्रातपदिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः शुल्लकेभ्यश्च वो नमो नमः रथिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः सच्चत्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जीषेभ्यो निशाखेभ्यश्च वो नमो नमः ईशकृत्यो दम्भकृत्यश्च वो नमो नमः हृदयभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतजन्मने च नमो गिरिशाय च शिविविष्टाय च नमो मीडुष्टमाय केशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नमः आशवेशाधिराय च नमः शीघ्रियाय च शीघ्र्याय च नमः ऊर्ण्याय च अवस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय